भगवते वासुदेवाय। अथ पंचदशोऽध्यायः। श्रीभगवानुवाच ऊर्ध्वमूलमधःशाखः प्राहुरव्ययम् छन्दांसि यस्य पर्णानि यस्तं वेद स वेदवेत्। अधश्चोर्ध्वं पश्यता तस्य शाखा गुणप्रबुद्धा प्रबालाः। अध्यसमूलाननुसन्ततानि कर्मानुबन्धीनि मनोसलोके। न रूपः स तथोपलभ्यते नातो न चादर न च सम्प्रतिष्ठा। अस्सधमेदं सुविरूढमूढः सङ्गसस्तेन चित्वा। ततः पदं तः परिमार्गितव्यं यस्मिन् गता नानिवर्तन्ते भूयो। त्वमेव चादं प्रपद्ये जितप्रवृत्ते प्रसिता पुराणी। निर्मालमोहाजितसङ्कदोषा जन्मनित्यभिर्भूतकामा। द्वन्द्वे विमुक्ता सुखदुःखसंज्ञे गच्छन्त मूढा पदमाभ्यन्तः। न तद्भासते सूर्यो न स सम्पूर्णपावकः। यद्गत्वा न निवर्तन्ते तद्धाम परमं मम। ममैवांशो जीवलोके जीवभूतः सनातनः। मनसस्थानीन्द्रियाणि प्रकृतिस्थानि कर्षति। शरीरेन्द्रियजवाप्नोति यच्चापि क्रामतीश्वरः। गृहीते तानि संयाति वायुर्गन्धानि वासयात्। श्रोत्रं चक्षुर्दर्शनं च रसनमुदानमेव च। अधिष्ठाय मनश्चाय विषयानुपसेवते। उत्क्राममसितं वापि गुञ्जानं बाहुनामितं। विमूढानानि पश्यन्ति च न चक्षुषः। यतन्तो योगिनश्चैनं पश्यन्तमवस्थितं। चेतन्तोऽप्यकृतात्मानो नैनं पश्येत् तथैव सः। यदादित्यगतं तेजो जगद्भासयतेऽखिलं। यच्चन्द्रमसि यच्चाग्नौ तत्तेजो विद्धिमामकम्। गावामि सर्वभूतानि धारयाम्यहमोजसा। पुष्णामि चौषधी सर्वा सोमो भूत्वा न सम्मक। अहं वैश्वानरो भूत्वा प्राणिनां देहमाश्रितः। प्राणापानसमायुक्तः पचाम्यन्नं चतुर्विधं। सर्वस्य चाहं हृदि सन्निविष्टो मत्स्मृतिज्ञानमपोहनं च। विदेश सर्वैरहमेव विद्याभिनयन्त्यकृत्यैर्विदेह चाहं। मामेवापुरुषो लोके क्षरसाक्षर एव च। क्षरः सर्वाणि भूतानि कूटस्थोऽक्षर उच्यते। उत्तमः पुरुषस्पन्यः परमात्मेहुदायुतः। यो लोकव्ययमाविश्य विभक्तव्य ईश्वर। यस्माक्षरमतीतोऽहम् अक्षरात्मैव चोत्तमः। अदृश्यलोके वेदे च प्रतितः पुरुषोत्तमः। यो मामेवं सम्मूढो जानाति पुरुषोत्तमः स सर्वविद्यते सर्वभावेन भारत। इति गुह्यतमं शास्त्रम् इदमुक्तमनः। यतो बुद्धः बुद्धिमान् स कुटकुटस्थः भारत। ओम तत्सदिति। श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे पुरुषोत्तमयोगे नाम पंचदशोऽध्यायः। श्रीकृष्णार्पणमस्तु।